श्री लक्ष्मी नृसिंहाय नमः। ध्यानम् श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगेन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम्। नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तंभश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशद्यं या पठेत् भक्त्या सर्वाभीष्टमवाप् नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तंभश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम्
त्रिशध्यं या पठेद् भक्त्या सर्वाभीष्टमवाप्। नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेद् भक्त्या सर्वाभीष्टमवाप्। नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेद् भक्त्या सर्वाभीष्टमवाप्। नारसिंहो महासिंहो दिव्यसिंहो महाबल
उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्तश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेत् भक्त्या सर्वाभीष्टमवाप्नोति नारसिंहो महासिंहो दिव्यसिंहो महाबलो उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्तश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेत् भक्त्या सर्वाभीष्टमवाप्नोति नारसिंहो महासिंहो दिव्यसिंहो महाबलो उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः
रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेत् भक्त्या सर्वाभीष्टमवाप् नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेत् भक्त्या सर्वाभीष्टमवाप् नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः
ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्तश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं यः पठेत् भक्त्या सर्वाभीष्टमवाप् नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्तश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं यः पठेत् भक्त्या सर्वाभीष्टमवाप् नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः
पंचाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृकृ शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्तश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेत् भक्त्या सर्वाभीष्टमवाप् नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पंचाननः परब्रह्म चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृकृ शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभु भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्तश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्चन्द्रकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशध्यं या पठेत् भक्त्या सर्वाभीष्टमवाप् नारसिंहो महासिंहो दिव्यसिंहो महाबल उग्रसिंहो महादेव स्तम्भश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पंचाननः परब्रह्म चाघोरो घोरविक्रमः
ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभो निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादृष्टायुध प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तृक् शिशुमारस्त्रिलोकात्मा ईशा सर्वेश्वरः विभो भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुपुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहु सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदृष्टो वज्रनखो महानन्दः परन्तपः सर्वयन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वर श्रीवत्साङ्क श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृते परमात्मा परं ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रह लक्ष्मी नृसिंह सर्वात्मा धीर प्रह्लादपालकः इदं लक्ष्मी नृसिंहस्य नाम्ना अष्टोत्तरं शतम् त्रिशद्यं या पठेद् भक्त्या सर्वाभीष्टमवाप्नोति।